बटुकभैरवस्तोत्रम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदा सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठा तनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरो भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधि त्रिलोचनो ज्वलन्नेत्र तृष्की च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बिडो मोहनस्तम्भे मारणचोवणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनीवस्कृद्वसे सर्वसिद्धिप्रदो वैद्य प्रभो विष्णुरितिविः अष्टोत्तरशतं नाम्ना भैरवस्य ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदा सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठा तनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरो भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधि त्रिलोचनो ज्वलन्नेत्र तृष्की च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बिडो मोहनस्तम्भे मारणचोवणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनीवस्कृद्वसे सर्वसिद्धिप्रदो वैद्य प्रभो विष्णुरितिविः अष्टोत्तरशतं नाम्ना भैरवस्य ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदा सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठा तनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरो भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान्
नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्र तृष्की च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बिडो मोहनस्तम्भे मारणाचोगणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनीवस्कृद्वसे सर्वसिद्धिप्रदो वैद्य प्रभो विष्णुरितिविः अष्टोत्तरशतं नाम्ना भैरवस्य ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदा सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठा तनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरो भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्र तृष्की च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बिडो मोहनस्तम्भे मारणाचोगणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनीवस्कृद्वसे सर्वसिद्धिप्रदो वैद्य प्रभो विष्णुरितिविः अष्टोत्तरशतं नाम्ना भैरवस्य ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदा सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठा तनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरो भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्र तृष्की च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखा
भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुंडी च नागयज्ञोपवीतकः जम्बिडो मोहनस्तंभे मारणाचो गणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनीवस्कृद्वसे सर्वसिद्धिप्रदो वैद्य प्रभो विष्णुरितिविः अष्टोत्तरशतं नाम्ना भैरवस्य ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदा सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठा तनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरो भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधि त्रिलोचनो ज्वलन्नेत्र तृष्की च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुंडी च नागयज्ञोपवीतकः जम्बिडो मोहनस्तंभे मारणाचो गणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनीवस्कृद्वसे सर्वसिद्धिप्रदो वैद्य प्रभो विष्णुरितिविः अष्टोत्तरशतं नाम्ना भैरवस्य ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदा सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठा तनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरो भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधि त्रिलोचनो ज्वलन्नेत्र तृष्की च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुंडी च नागयज्ञोपवीतकः जम्बिडो मोहनस्तंभे मारणाचो गणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनीवस्कृद्वसे सर्वसिद्धिप्रदो वैद्य प्रभो विष्णुरितिविः अष्टोत्तरशतं नाम्ना भैरवस्य ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्
शमशानवासी मांसासी खर्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदा सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठा तनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरो भैरवीनाथो भूतको योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधि त्रिलोचनो ज्वलन्नेत्र तृष्की च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बिडो मोहनस्तम्भे मारणाचोगणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनीवस्कृद्वसे सर्वसिद्धिप्रदो वैद्य प्रभो विष्णुरितिविः अष्टोत्तरशतं नाम्ना भैरवस्य ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदा सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठा तनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरो भैरवीनाथो भूतको योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधि त्रिलोचनो ज्वलन्नेत्र तृष्की च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुण्डी च नागयज्ञोपवीतकः जम्बिडो मोहनस्तम्भे मारणाचोगणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनीवस्कृद्वसे सर्वसिद्धिप्रदो वैद्य प्रभो विष्णुरितिविः अष्टोत्तरशतं नाम्ना भैरवस्य ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदा सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठा तनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरो भैरवीनाथो भूतको योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान्
नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधि त्रिलोचनो ज्वलन्नेत्र तृष्की च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः जम्बिडो मोहनस्तम्भे मारणाचोगणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनीवस्कृद्वसे सर्वसिद्धिप्रदो वैद्य प्रभो विष्णुरितिविः अष्टोत्तरशतं नाम्ना भैरवस्य ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदा सिद्धसेवितः कङ्कालः कालशमनः कलाकाष्ठा तनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः अभीरो भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधि त्रिलोचनो ज्वलन्नेत्र तृष्की च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीशखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः जम्बिडो मोहनस्तम्भे मारणाचोगणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधि कान्तः कामिनीवस्कृद्वसे सर्वसिद्धिप्रदो वैद्य प्रभो विष्णुरितिविः अष्टोत्तरशतं नाम्ना भैरवस्य